अथ श्रीवाराही द्वादशनामस्तोत्रम्। हयग्रीव उवाच। शृणु द्वादशनामानि तस्या देव्या घटोद्भव। यदा कर्णनमात्रेण प्रसन्ना सा भविष्यति। पञ्चमी दण्डनाथा च सङ्केता समयेश्वरी तथा समयसङ्केता वाराही पोत्रिणी शिवा। वार्ताली च महासेनाप्याज्ञा चक्रेश्वरी तथा अरिघ्नी चेति सम्प्रोक्तं नाम द्वादशकं मुने। नाम द्वादशकाभिख्य वज्रपञ्चरमध्यगः सङ्कटे दुःखमाप्नोति न कदाचन मानवः। एतैर्नामभिरभ्रस्ताः सङ्केतां बहुतुष्टुवुः।